इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः पुनीत त्रिपाठी। आदौ मुख्य वार्ताः। राष्ट्रपतिना द्रौपदी मुर्मू वर्यया अद्य राष्ट्रस्य समग्र प्रगतये विकासानुशासनयोः पथि अग्रे सारितुं कश्मीरस्य युवानः समाहूता। राष्ट्रपति वर्या कश्मीर विश्वविद्यालयस्य 20तमं दीक्षांत समारोहं समाबोधयत्। सूचना प्रसारण मंत्री अनुराग ठाकुरः अद्य नवदिल्ल्यां भारतस्य स्वातंत्र्य संग्रामस्य विस्मारितान् वीरयोद्धृन् स्मरितुं केटीबी भारत हैं हम इति एनिमेशन चलचित्र श्रृंखलायाः शुभारंभं विहितवान्। इज़राइल देशेन हमासं विरुद्ध्य गाजा क्षेत्रे युद्धविमानकैः कृतेषु प्रहारेषु 200+ अधिकाः जनाः मारिताः। मंत्रिमण्डलेन डिजिटल प्रौद्योगिकी क्षेत्रे सहयोगम् अधिकृत्य भारत फ्रांसयोः मध्ये सन्धिज्ञापनाय स्वीकृतिः प्रदत्ता। अपि च विदेश मंत्री डॉक्टर जयशंकरः सुदृढ़ हिंद महासागर समुदायस्य निर्माणं कर्तुं भारतस्य प्राथमिकतां सबलं प्रतिपादितवान्। अथ वार्ताः विस्तरेण। राष्ट्रपतिना द्रौपदी मुर्मू वर्यया अद्य राष्ट्रस्य समग्र प्रगतये विकासानुशासनयोः पथि अग्रे सारितुं कश्मीरस्य युवानः समाहूता। राष्ट्रपतिवर्या कश्मीर विश्वविद्यालयस्य 20तमं दीक्षांत समारोहं संबोधयति आसीत्। सा प्रावोचत् यत् महतोः गर्वस्य विषयः अयं यत् कश्मीर विश्वविद्यालये प्रवेशं कुर्वतां विद्यार्थिनां 5% महिलाः सन्ति। श्रीमती मुर्मू वर्या प्रोक्तवती यत् हिमालयस्य पारिस्थितिक्यां स्थिते जम्मू कश्मीर सदृशे क्षेत्रे विकास परक शिक्षा महत्वपूर्णा वर्तते। अस्मिन् अवसरे स्नातकेभ्यः तेषां उपलब्धिषु वर्धापयन्ति। राष्ट्रपति वर्या प्रोक्तवती यत् युवानः शिक्षया सहैव देशकल्याणाय समाजसेवायाम् अपि योगदानं कुर्युः। उपराज्यपालः मनोज सिन्हा स्वकीये भाषणे मुर्मू वर्यया जम्मू कश्मीरस्य प्रथम यात्राम् अधिकृत्य तस्याः स्वागत सत्कारं विहितवान्। सः प्रोक्तवान् यत् केन्द्रशासित प्रदेशाय महतो गर्वस्य विषयः अस्ति यत् महिलाभिः अद्य सर्वाधिक स्वर्ण पदकानि समर्जितानि सन्ति। इतः पूर्वं राष्ट्रपति वर्यया श्रीनगरे सेना मुख्यालयस्य यात्रां विधाय युद्धस्मारके पुष्पाञ्जलिः समर्पितः। सूचना प्रसारण मंत्री अनुराग ठाकुर अद्य नवदिल्ल्यां केटीवी भारत हैं हम इति एनिमेशन चलचित्र श्रृंखलायाः शुभारंभं विहितवान्। सः प्रोक्तवान् यत् प्रधानमन्त्रिणा नरेन्द्र मोदिना स्वतंत्रता संग्रामे योगदान प्रदातृभ्यः सेनानिभ्यः श्रद्धांजलिः समर्पितुं स्वतंत्रतायाः अमृत महोत्सवस्य परिकल्पना विहिता आसीत्। अयं स्वतंत्रता संग्रामः देशस्य विस्मारितान् योद्धृन् स्मर्तुम् एकः महत्वपूर्णः प्रयासः आसीत्। श्री ठाकुरः प्रोक्तवान् यत् एनिमेशन चलचित्रस्य पात्राणि कृष त्रिश बाल्टी बॉय च एकेन विचित्र प्रकारेण स्वतंत्रता सेनानीनां कथां प्रस्तौष्यन्ति। ध्यानास्पदं वर्तते यत् भारत हैं हम एनिमेशन श्रृंखला अस्य मासस्य 15 दिनांकात् आरभ्य दूरदर्शन अमेजॉन प्राइम वीडियो नेटफ्लिक्स चेत्यादिषु मनोरंजन पटलेषु समारप्स्यते। श्री ठाकुरः प्रोक्तवान् यत् 12 भारतीय भाषासु 7 अन्ताराष्ट्रियभाषासु च अयम् अप्रतिम प्रयोगः विहितः अस्ति येन न केवलं देशः अपि तु सम्पूर्णः विश्वम् अस्माकं वीरनायकैः अवगतं भवितुं शक्यते। सः पुनः आवोचत् यत् स्वातन्त्र्यानन्तरं विद्यार्थिनः केवलं स्वल्पैः जनानां विषये समबोधिताः परञ्च बिरसा मुण्डा रानी अब्बाक्का सदृशाः जनानाम् अनेके जनाः सन्ति येषां स्वातन्त्र्यसंग्रामे महत्वपूर्ण भूमिका आसीत्। सूचना प्रसारण मंत्री प्रोक्तवान् यत् भारतस्य इतिहासं अल्प चर्चितान् नायकान् चाधिकृत्य सूचनां प्रदातुं स्वतंत्रतायाः अमृत महोत्सवानन्तर्गतं लक्षाधिकाः कार्यक्रमाः समायोजिताः। अस्मिन् अवसरे सूचना प्रसारण सचिवः अपूर्व चन्द्रा प्रसार भारत्याः मुख्य कार्यकारी अधिकारी गौरव द्विवेदी
केन्द्रीय संचार विभाग से महानिदेशक धीरेन्द्र ओझा ग्राफिटी एनिमेशन मल्टीमीडिया इत्यस्य मुंजाल श्राफः च उपस्थिताः आसन्। संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair इत्यत्र अथ newsonair चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। इस्राइल हमासयोः मध्ये द्वंद्व इति अपि भीषणः संजातः। इस्राइल देशेन प्रोक्तं यत् तेन गजापट्टी क्षेत्राणि हमासस्य नियंत्रण क्षेत्रात् प्रति गृहीतानि। तेन इदमपि प्रोक्तं यत् इस्राइल देशस्य युद्धविमानैः गजाक्षेत्रे हमासस्य 94,200+ अधिकानि निवासस्थलानि लक्ष्यीकृतानि सन्ति। सूचना संचारणानुसारी अधुना यावत् अस्मिन् युद्धे द्वयोरेव पक्षयोः 200+ अधिकाः जनाः मारिताः सन्ति। अस्मिन् मध्ये अमेरिकया इस्राइल देशाय युद्धसम्बन्ध सहायं सम्प्रेषितम् अस्ति। राष्ट्रपतिना जो बाइडेन इत्यनेन प्रोक्तं यत् इस्राइल देशोपरि हमासस्य आक्रमणानन्तरं वर्तमानस्थितिः अवलोक्यते। तेन इस्राइल देशाय अमेरिकीयाः पूर्ण समर्थनम् आश्वासितम् अस्ति। अमेरिकायाः विदेशमंत्री एंटनी ब्लिंकन अद्य इस्राइल देशं संप्राप्य इस्राइल देशस्य वरिष्ठ नेतृभिः साकं वार्तां विधास्यन्ति। तदनन्तरं जॉर्डन देशं प्रति यास्यति, यस्मिन् मध्ये यूरोपीय संघस्य विदेश मंत्रिभिः ओमेन खाड़ी देशानां नेतृभिः सह जातस्य आपत्कालोपवेशनानन्तरं फिलिस्तीन प्राधिकरणाय देय सौविध्यं निलंबितं कर्तुं स्वीय पुरातन निर्णयः परिवर्तितः। संघेन प्रोक्तं यत् सः इज़राइल देशोपरि हमासस्य आक्रमणं संदर्शन अस्याः सहायतायाः तत्काल समीक्षां करिष्यति, येन धनराशेः दुरुपयोगः न स्यात्। यूरोपीय संघस्य मुख्य राजनयिकः बोरेलः प्रोक्तवान् यत् यूरोपीय संघस्य अधिकांशदेशाः इज़राइलस्य समर्थनपक्षे आसन्। सः इदमपि प्रोक्तवान् यत् हमासस्य आक्रमणं विरुध्य इज़राइल देशस्य प्रत्युत्तर कार्याचरणेन केषाञ्चित् अन्ताराष्ट्रिय नियमानाम् अपि उल्लङ्घनं सञ्जातम् अस्ति। संयुक्तराष्ट्रं पूर्वमेव प्रोक्तवान् यत् यदि महन्तः संख्याकाः जनाः जल विद्युत भोजन सौविध्य वञ्चिताः भवन्ति तर्हि अनेन अन्ताराष्ट्रिय नियमानाम् उल्लङ्घनं भविष्यति। डेनमार्क स्वीडन देशौ प्रोक्तवन्तौ यत् तौ मानवीय सहायं विहाय फिलिस्तीन विकास सहायं अवरोधयतः। मंत्रिमंडलेन डिजिटल प्रौद्योगिकी क्षेत्रे सहयोगम अधिकृत्य भारत फ्रांसयोः मध्ये संधि ज्ञापनाय स्वीकृतिः प्रदत्ता। अस्योद्देश्यं डिजिटल प्रौद्योगिकीभिः सम्बद्धानां सूचनानां सहयोगस्य आदान प्रदानस्य च वर्धनम् अस्ति। भारत फ्रांसौ चिरकालात् परस्पर रणनीतिक सहयोगिनौ स्तः, सहैव तौ डिजिटल इको सिस्टम इत्येतत् परस्पर सहयोगं च वर्धितुं प्रतिबद्धौ स्तः। अनेन नागरिकाणां सशक्तिकरणं भवति, सहैव डिजिटल शताब्धौ तेषां पूर्ण सहभागित्वं सुनिश्चितं क्रियते। हिन्दमहासागरस्य देशानां स्थिर समृद्धि करणाभियाने भारतेन हिंद महासागर परिधीय संगठनम IORA इत्यस्य उपाध्यक्ष पदं समारूढम्। कोलंबो नगरे अस्य संगठनस्य 23rd मंत्रिस्तरीय परिषदं संबोधयन् विदेश मंत्री डॉक्टर जयशंकरः हिंद महासागर समुदायस्य निर्माणं कर्तुं भारतस्य प्राथमिकतां सबलं प्रतिपादितवान्। सः प्रोक्तवान् यत् भारतं अस्मिन् क्षेत्रे घनिष्ठ सहयोगं वर्धितुं इच्छति। विदेश मंत्रिणा सुरक्षितस्य हिंद महासागरस्य महत्त्वं प्रकाशितं। तेन अस्मिन् प्रकरणे भारतस्य सागर पड़ोस प्रथम इत्यनयोः नीत्योः वैशिष्ट्यम् अपि प्रतिपादितम्। सः प्रोक्तवान् यत् हिंद महासागर क्षेत्रस्य वैश्विक समुद्र मार्ग व्यापारे सुरक्षायां च भारतस्य महत्त्वपूर्ण भूमिका अस्ति। इति वार्ताः।